भग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। श्रीमद्भागवतस्य दशमस्कन्धस्य सप्ताशीतितमस्य अध्यायस्य सप्तदशः श्लोकः। अस्य श्लोकस्य पदानि पदार्थाश्च यथासंभवं प्रतिपादितानि। श्लोकः वर्तते धृतय इव श्वसन्त्यसुभृतो यदि तेनुविधा महदहमादयोण्डमसृजन् यदनुग्रहतः पुरुषविदोऽन्वयोऽत्र चरमोन्नमयादिषु यः सदसतः परं त्वमथ यदेष्ववशेषमृतम्। अत्र पूर्वार्धे प्रथमं वाक्यं वर्तते श्वसन्ति, श्वासं गृह्णन्ति, जीवन्ति, जीवनं धारयन्ति। के इति कर्तृप्रश्नः भवति। तत्र कर्तृपदं वर्तते असुभृतः। असुन प्राणान् ये बिभ्रति धारयन्ति ते असुभृतः प्राणिनः। अतः अर्थः जातः प्राणिनः असुभृतः प्राणिनः श्वसन्ति। असुभृतः इति पदस्यापि यः अर्थः तेन प्राणधारणम् अर्थः प्रतीयते। श्वसन्ति इत्यस्य अपि श्वासग्रहणं प्राणधारणम् एव वर्तते। असुभृतः श्वसन्ति इति द्वाभ्यां पदाभ्याम् अभिधावृत्त्या एकः एव अर्थः प्रतिपाद्यते। अशुभृत शब्देन असु प्राण धारण कर्तारः उच्यन्ते। श्वसन्ति इति पदेनापि श्वासग्रहणकर्तारः अर्थात प्राणधारण कर्तारः एव उच्यन्ते। श्वस धातोः तिप् प्रत्ययः तिङ् प्रत्ययः सोपि कर्तारम् अर्थं वदति। असुभृत इत्यत्र क्विप प्रत्ययः अपि कर्तरी विहितः
अतः कर्तारम एव बोधयति। किंतु व्याकरण शास्त्र दृष्ट्या विशेष्य विशेषण भावस्य भेदः वर्तते। श्वसन्ति इत्यत्र तिङ् बोध्यः कर्ता श्वसन क्रियायां विशेषणं भवति, किंतु अशुभृतः इत्यत्र कृदवाच्यः यः कर्ता वर्तते स कर्ता विशेष्यः वर्तते, प्रधानभूतः वर्तते, किंतु अर्थः समानः एव। येषां मते तिङः अर्थः कर्ता वर्तते, तिङ् रूपस्य प्रत्यार्थस्यैव प्राधान्यं स्वीक्रियते, तर्हि तेषां मतं यदि यत्र स्वीक्रियते तर्हि श्वसन्ति इत्यस्य अर्थः प्राणधारणकर्ता, प्राणधारणकर्तारः। एवं च अशुभृतः अस्यापि अर्थः प्राणधारणकर्तारः। एवं अर्थस्य एकत्वेन अन्वयः अत्र न संभवति। अतः द्वयोः मध्ये एकस्मिन् पद्ये लक्षणा स्वीकर्तव्या। तदा श्वसन्ति इति पदे लक्षणा स्वीक्रियते। श्वसन्ति इत्यस्य अर्थः सफल प्राणधारणकर्तारः। एवं श्वसन्ति इत्यस्य प्राणधारणरूपः यः वाच्यः अर्थः सः सफल प्राणधारण रूपे अर्थे परिणतः भवति। अतः अत्र साहित्यशास्त्र दृष्ट्या अर्थांतर संक्रमित वाच्यध्वनिः स्वीकर्तुं शक्यते। माने सफल जीवनाः ते भवन्ति, सफल प्राणधार तेषां प्राणधारणं सफलं वर्तते। तेषामेव सफलं प्राणधारणं वर्तते। व्यङ्ग्यं भवति तेषामेव जीवनं वस्तुतः प्रशस्तं वर्तते। अन्ये तु प्राणिनः बहवः अत्र सन्ति, किन्तु ते प्राणिनः सफल जीवनाः सन्ति। अतएव श्वसन्ति इति पदस्य जीवन्ति इति वाच्यार्थः श्रीधरस्वामिना प्रतिपादितः। पुनः अग्रे लिखितं सफल जीवना भवन्ति, सफलं जीवनं येषां ते भवन्ति। एवं अत्र अर्थांतर संक्रमित वाच्यध्वनेः उदाहरणं वर्तते साहित्यशास्त्र दृष्ट्या। तर्हि अर्थः जातः प्राणिनः श्वसन्ति, ते जीवाः श्वसन्ति।
सफलम प्राणान् धारयन्ति, तेषां प्राणधारणं सफलं वर्तते, प्रशस्तं वर्तते, तेषां जीवनं प्रशस्तं। कथं जीवनं प्रशस्तं कथं भवति? किम अधिकधनार्जनेन, अधिकेन यशसा, अधिकं प्रशस्तं जीवनम आनंदमयं जीवनम। यस्य जीवनकालः प्रतिक्षणं आनंदमयः भवति, नित्यानंदमयः भवति, परमात्म लीनतया सदा सुखमयः भवति, ते एव सफल जीवनाः इति वक्तुं शक्यन्ते। अतः स्वामिनः व्याख्यायाः अनुसारेण अर्थः जातः असुभृतः। अत्रापि सर्वनाम पदं दत्तं वर्तते। हाँ, अग्रे अस्ति ते इति, किन्तु तत्र ते इति तु युष्मत् पदार्थः वर्तते। अतः कर्तृत्वेन असुभृतः इति पदं ध्येयम्। असुभृतः श्वसन्ति, जीवन्ति, सफलं जीवनं धारयन्ति। कदा ते वस्तुतः श्वसन्ति? तदा उच्यते यदि ते अनुविधाः भवन्ति। भवन्ति इति क्रियापदम् अध्याहार्यम्। यदि ते अनुविधा भवन्ति, ते तव भगवतः अनुविधा भवन्ति, अनुवर्तिनः भवन्ति। अर्थात ये जीवाः तव भक्ताः भवन्ति। अनुविधाः इति पदस्य व्युत्पत्तिः पूर्वम् अभिहिता। अनु उपसर्गः, वि उपसर्गः, धा धातुः। तस्मात् आतश्चोपसर्गे इति सूत्रेण कर्तरि क प्रत्ययः विदधति, ये अनुसरन्ति, ये अनुवर्तन्ते, ते जीवा। ये असुभृतः जे प्राणिनः तव भगवतः परमात्मनः अनुविधाः भवन्ति, अनुवर्तिनः भवन्ति, भक्ताः भवन्ति, ते एव असुभृतः प्राणिनः वस्तुतः जीवन्ति। ये तव भक्ताः न सन्ति, ते त्रिविध तापे पच्यमानाः दुःखेन स्वकीयं जीवन समयं क्षपयन्ति। अतः ते वस्तुतः न श्वसन्ति, ते विफल जीवनाः सन्ति। यदि असुभृतः तव अनुविधा भवन्ति, तव भक्ताः भवन्ति, त्वदनुवर्तिनः भवन्ति, तदा इति पदम् अध्याहार्यं। तदा
असुभृतः त्वदनुवर्तिनः यसुभृतः श्वसन्ति श्वासं गृह्णन्ति इत्यर्थः। अतएव उक्तम टीकायाम असुभृतः नराः प्राणिनः तत्रापि प्राणिनः बहवः सन्ति तत्र प्राणिषु अधिकारित्वेन अत्र असुभृत् शब्देन नराः मानवाः एव ग्राह्याः। एषामेव पुरुषार्थे अधिकारः इदं मानवं जन्म मानवं शरीरं तादृशं वर्तते येन अधोपि गन्तुं शक्यते उपरि अपि आगन्तुं शक्यते। कर्म प्रधानम् एतत् मानवं शरीरं तो नराणामेव अधिकारित्वेन मुख्यतः अधिकारित्वेन असुभृतः नराः इति व्याख्यानं कृतं स्वामिना। तो असुभृतः नरा यदि ते अनुविधा भवन्ति, यद्यपि गजादयः अपि भगवद्भक्ताः सन्ति तथापि प्राधान्येन अत्र मानवस्य ग्रहणं शास्त्राणां प्रवृत्तिः मानवानां कल्याणाय मुख्यतः वर्तते। तो असुभृतः नरा यदि ते अनुविधाः अनुविदधति इति अनुविधाः अनुवर्तिनः भवन्ति तदा त्वद्भक्ता भवन्ति तदा श्वसन्ति तदा ते सफल जीवनाः भवन्ति। पुनः यत्र अस्य वाक्यस्य अर्थं प्रतिपादयितुम् अध्याहारः विधीयते। इतरथा अन्यथा यदि असुभृतः नराः तव अनुविधाः न भवन्ति तव भक्ताः न भवन्ति तदा ते असुभृतः श्वसन्ति। कथमिव तत्र उदाहरणं दीयते धृतयः इव। धृतिः लौहकारस्य गृहे या भस्त्रा भवति, हिंदी भाषायां भाति भाथी वा भवति, तस्याः अपि ततः अपि वायुः निःसरति, वायुः तस्मिन् प्रविशति। भस्त्रायपि श्वसीति, भस्त्रायपि धृतिः अपि श्वासं गृह्णाति। अर्थात तत्र चर्ममय्यां भस्त्रायां वातः प्रविशति निःसरति, येन अग्निः प्रदीप्तः भवति। तत्र अग्नौ लौहधातुः द्रवितः भवति। तो भस्त्रायाः श्वासः यथा जड़भूतायाः भस्त्रायाः श्वासः यथा वर्तते तथैव भगवतः अभक्तानां श्वासः पुरुषार्थ साधकत्वाभावेन निष्फलः वर्तते। इतरथा अन्यथा ते असुभृतः प्राणिनः धृतयः इव भस्त्राः इव श्वसन्ति श्वासं गृह्णन्ति।
ये तव भक्ताः भवन्ति तेषां प्राणधारणं जीवनं सफलं वर्तते, और ये भक्ताः न भवन्ति तदा तेषां जीवनं भस्त्रा इव व्यर्थम्। भस्त्रायां यथा वातस्य प्रवेशः निर्गमश्च भवति, तथैव भगवतः अभक्तानां नासिकारन्ध्रतः नासिकाछिद्राभ्यां वातः प्रविशति निःसरति च तद्रितयैव श्वसन्त्यसुभृतो यदि तेनुविधा इति वाक्यं जातम्। यदि असुभृतः यदि ते अनुविधा भवन्ति तदा ते श्वसन्ति सफलं श्वासं गृह्णन्ति, इतरथा धृतयः इव निष्फलश्वासाः सन्ति इति एकस्य वाक्यस्य अर्थः। अत्र धृतिः भस्त्रा उपमानत्वेन प्रयुक्ता वर्तते। तो धृतयः उपमानानि सन्ति, असुभृतः उपमेयाः सन्ति प्राणिनः नराः। ते अभक्ताः नराः उपमेयभूताः अत्र सन्ति। इव शब्दः यत्र वर्तते उपमावाचकः सोऽस्ति। एवं श्वसन्ति इति श्वसनक्रिया साधारण धर्मः वर्तते। तद्रिति रूपस्य उपमानस्य असुभृत रूपस्य उपमेयस्य उपमावाचकस्य इव शब्दस्य च एवं च श्वसन्ति इति साधारण धर्मवाचकस्य शब्दस्य प्रयोगात् अत्र पूर्णोपमा वर्तते। यत्र चतुर्णां प्रयोगः भवति उपमेयस्य उपमानस्य उपमावाचकस्य साधारणधर्मस्य च, तदा पूर्णोपमा भवति। पूर्णोपमापि श्रौती भवति आर्थी च। सादृश्यं वर्तते उपमा। त इव शब्दस्य अर्थः वर्तते सादृश्यम्। इव शब्दः श्रवणमात्रेण सादृश्य रूपाम् उपमां बोधयति, किन्तु यदा तुल्य शब्दस्य प्रयोगः क्रियते, धृति तुल्याः इति यदि क्रियते, तदा तु तुल्य शब्दः सदृश शब्दः वस्तुतः सादृश्यवतः वाचकः वर्तते, न तु सादृश्यस्य। अतः सादृश्यवतः प्रतीतिः भवति सदृश शब्दात्, तुल्य शब्दात्, सम शब्दात् सादृश्यवतः अर्थस्य प्रतीतिः भवति। सादृश्यवतः अर्थस्य प्रतीत्या पुनः सादृश्यस्य प्रतीति भवति। अर्थतः तत्र सादृश्यम् अवगतं भवति। अतः तत्र तुल्यादि शब्द प्रयोगे आर्थी उपमा उच्यते। अर्थतः अर्थात आगता उपमा, सादृश्यवान यः अर्थः तस्मात् आगता उपमा आर्थी उच्यते। किंतु इव शब्दस्य सादृश्यवान सादृश्यवत
इति अर्थः नास्ति, सादृश्यम् एव अर्थः वर्तते, अतः श्रौति वर्तते। एवं अस्मिन् वाक्ये श्रौति पूर्णोपमालङ्कारः वर्तते। श्वसन्ति इत्यत्र अर्थांतर संक्रमित वाच्य ध्वनिः वर्तते इति साहित्यशास्त्र दृष्ट्या अत्र एवं विचारः कर्तुं शक्यते। त एवं जातं ते नराः सफल जीवनाः सन्ति ये तव भक्ताः भवन्ति इति श्रुतयः भगवन्तं प्रति बोधयन्ति। एवं श्रुतिभिः बोधितः भगवान् श्रुतिः प्रति प्रष्टुं शक्नोति, भोः श्रुतयः ये मम भक्ताः न भवन्ति तेषां जीवनं विफलं कथं भवति। मनुष्याणां जन्म वर्तते पुरुषार्थलाभाय, अतएव उच्यते धर्मार्थ काम मोक्षाणां यस्यैकोपि न विद्यते अजागलस्तनस्यैव तस्य जन्म निरर्थकम्। अजा भवति छागी, तस्याः गले स्तनाकारः मांसपिण्डः कदाचित् भवति, स स्तनाकारः वर्तते, किन्तु ततः दुग्धं न निःसरति। त अजागलस्तनः यथा भवति तथैव यः नरः न धर्मं करोति, न अर्थम उपार्जयति, न कामं सेवते, न च मोक्षस्य योग्यतां चित्तशुद्धिं संपादयति, तस्य जन्म निरर्थकं भवति। अतः भगवान पृच्छति तेषां धर्मः यदि न भवति तो न भवतु, मोक्षः यदि न भवति मम अभक्तानां तर्हि न भवतु, किन्तु कामरूपः पुरुषार्थस्तु मम अभक्तैः अपि प्राप्तुं शक्यते। अर्थरूपः पुरुषार्थः मम अभक्तैः अपि प्राप्तुं शक्यते। एतन्नास्ति यत् पूर्णरूपेण मम भक्तानां जीवनं निष्फलं भवति इति भगवत्पक्षतः प्रश्नः शक्यते विधातुं। तदा श्रुतयः वदन्ति भगवतः अमुम् एव अभिप्रायं स्वीकृत्य श्रुतयः वदन्ति महदहमादयः अंडम् असृजन् यदनुग्रहतः। अत्र श्रीधर स्वामिना एव भगवत पक्षतः एवं प्रश्नः समुत्थाप्यते, ननु अभक्तानामपि कामादि फलम् अस्ति एव, तर्हि कथं विफल जीवना। तर्हि श्रुतयः उक्तवत्यः महदहमादयः अंडम् असृजन् यदनुग्रहतः। असृजन् सृष्टवन्तः रचितवन्तः के तो महदहमादयः, महत्तत्वम् अहंकारः एवं अन्यानि अपि यानि तत्वानि सन्ति
तानि आदि शब्देन यत्र ग्रहीतुं शक्यन्ते अतः महदादीनि तत्वानि महदादयः पदार्थाः अंडम शरीरम ब्रह्मांडम अथवा ब्रह्मांडे यत् किंचिदपि वर्तते तत् महदादीनामेव कार्यं वर्तते। महदादीनां जन्यं वर्तते यत् किंचित वर्तते। तो महदादयः अंडम संघीभूय संहत्य अंडम असृजन शरीरम असृजन ब्रह्मांडम असृजन या ब्रह्मांडांतर्गताः ब्रह्मांडांतर्गतम यद वस्तु तदपि असृजन। यदि कश्चित् भवतः अभक्तः अर्थम धनम लब्धुम ईप्सति तदा तत् धनम तस्य भक्तस्य शरीरं च महदादिभिः तत्त्वैः निर्मितं वर्तते। यदि भवतः कृपा न भवति तर्हि महदादयः तस्य अभक्तस्य कृते किमपि न सृजन्ति। महदादीनि तत्वानि भक्तानामेव कृते त्वद्भक्तानां भवतः यत्र अनुग्रहः वर्तते कृपा वर्तते ततः एव महदादीनि तत्वानि अंडम असृजन। तो यदनुग्रहतः यस्य अनुग्रहात् तर्हि अनुग्रह ग्रह नाम कृपा अनुकंपा। तो यस्य भवतः अनुग्रहात् महदहमादयः अंडम सृजन्ति। अतः भवतः यदि अनुग्रहः न भवेत् तर्हि तेषां भक्तानां कृते भोग्यं यद् वस्तु वर्तते तद् वस्तु महदादिभिः स्रष्टुं न शक्यते। पूर्वम् उक्तं श्रीमद्भागवतेऽपि महदादीनि प्रकृतेः महदादीनि सर्वाणि तत्वानि उत्पन्नानि सर्वेषु तत्वेषु अहंकारः आसीत् अहमेव श्रेष्ठः त्वं न्यूनः मत्तः। यदि क्वचित् समाजे राष्ट्रे ग्रामे वा परिवारे वा सर्वे आत्मानं श्रेष्ठं मन्यन्ते तर्हि तत्र अंगांगी भावः न भवति। काचन सृष्टिः किमपि कार्यं न सिद्ध्यति। अतएव उक्तं वर्तते अनायकास्तु नश्यन्ति नश्यन्ति बहुनायकाः। बहवः यत्र नायकाः प्रधानभूताः सन्ति तत्र नाशः भवति काचिदपि सृष्टिः न भवति। एवं सृष्टेः आरम्भे महदादीनि तत्वानि परस्परम् अंगांगी भावेन मेलितुं न तत्पराणि आसन्। देव शब्देन तानि तत्वानि तत्र तृतीय स्कन्धे प्रतिपादितानि सन्ति। देवाः तत्त्वरूपाः देवाः परस्परं प्रतिस्पर्धमानाः
सृष्टये अंगांगी भावं न अभजन तदा त्वमेव भगवान तत्र प्रविष्टवान। भगवती तत्वेषु प्रविष्टेषु नियम्य नियामक भावः जातः। कश्चित् नियम्यः अभवत् ततश्च किंचित तत्वं नियामकम् अभवत्। तो नियम्य नियामक भावः अंगांगी भावः तत्वेषु भवतः प्रवेशादेव जातः। अतएव उच्यते तत्सृष्ट्वा तदेव तत्प्राविशत्। तो यस्य अनुग्रहतः यस्य भवतः कृपातः प्रवेशात्, श्रीधर स्वामी लिखति यस्य भवतः प्रवेशात् कार्य कारणानुग्राहकत्वेन भगवतः जीवन हेतोः तवा भजने कृतघ्नानां तदपि न सिद्ध्येत। मने कामादि फलम् अपि तत्वानि दातुं न सन्ति। यदि केनचित् धनं लभ्यते तर्हि तत्र भगवतः अनुग्रहः वर्तते। तत्वेषु भगवतः प्रवेशः वर्तते। यद्यपि प्रवेशः तस्य भवति यः परिच्छिन्नः भवति। कश्चित् पुरुषः अस्ति परिच्छिन्नः, स गृहे प्रविशति गृहात् निःसरति। तथैव भगवान् कथं व्यापकः परमात्मा कथं स्वसृष्टेषु तत्त्वेषु प्रवेष्टुम् अर्हति। तर्हि अत्र भगवत्पादेन शंकराचार्येण उक्तं वर्तते उपलब्धित्वमात्रं बोध्यते। कि यह यत्र प्रविशति स तत्र उपलभ्यते। तो एतेषु तत्त्वेषु भगवान् लभ्यते। अतः सर्वेषु तत्त्वेषु तस्य वर्तमानत्वेन येन केनचिदपि रूपेण तस्य उपासना विधीयते। भगवतः अनुग्रहं विना महदादीनि अंडम भोग्यजातं भोगस्य साधनं शरीरं वा स्रष्टुं न प्रभवन्ति। तो यस्य अनुग्रहतः यस्य तत्वेषु नियम्य नियामक भावेन कार्यकारणानुग्राहकत्वेन प्रवेश रूपात् तत्संबंध रूपात् अनुग्रहात् महदहमादयः अंडम असृजन्। अतएव अस्माभिः श्रुतिभिः प्रतिपाद्यते यत् तव अभक्तानां कामादि पुरुष कामः अर्थश्चापि न सिद्ध्यतः। अतः त्वद्भक्तिरहितानां कस्यचिदपि पुरुषार्थस्य असिद्ध्या निष्फलं जीवनं भवति। अतः ते धृतयः इव एव वृथा श्वासं गृह्णन्ति इति पूर्वार्धस्य अस्य पद्यस्य अर्थः वर्तते। असुभृतः यदि ते अनुविधा भवन्ति तव भक्ताः भवन्ति त्वदनुवर्तिनः भवन्ति तदा ते श्वसन्ति सफल जीवना भवन्ति सफलं श्वासं प्रशस्तं श्वासं गृह्णन्ति आनंदमयत्वेन। और यदि ते अनुविधाः न भवन्ति तदा ते धृतयः इव विफलं श्वासं गृह्णन्ति। त्वद्भक्तानां
कामादि फलम अपि न संभवति यतः यदनुग्रहतः तव भगवतः अनुग्रहादेव महदहमादयः महदादीनि तत्वानि अंडम सृजन्ति शरीरं सृजन्ति ब्रह्मांडं सृजन्ति या असृजन् सृष्टिं कृतवन्तः तदनुग्रहादेव यदि भवतः न अनुग्रहः तर्हि तत्वानि अपि कामादि फलं दातुं न अलं सन्ति इति अस्य पद्यस्य यः पूर्वार्धः तस्य वर्तते भावः। एवं अद्य एतावदेव अग्रिमे दिने उत्तरार्ध विषये विचारः करिष्यते। ओम शांति शांति शांति।